स्वाहा अग्न आयुंषि पवस आसुवोर्जमिषं च नः आर्यपादस्वदुच्छुनां स्वाहा इदमग्नये पवमानाय इदं नमः ॐ भूर्भुवः स्वाहा अग्निरिषे पवमानः पाञ्चजन्यः पुरोहितः त्रमीमहे महालयं स्वाहा इदमग्नये पवमानाय इदं नमः ॐ भूर्भुवः स्वाहा अग्निपवस्व सभा अस्मे वर्चसु वीर्यं ददद्रैमयि पोषं स्वाहा इदमग्नये पवमानाय इदं नमः ॐ भूर्भुवः स्वाहा प्रजापतिन त्वदेतान्यो विश्वा जातानि परिता बभूव यत्कामासि जुहुम सन्नो अस्तु वयं स्याम पतयोरयीनां स्वाहा इदं प्रजापतये इदं नमः ॐ त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य वीरो वयासि शिष्टः यजिष्ठो वह्नितमः शोषुचानो विश्वदेशांसि प्रमुमुग्ध्य स्वाहा इदमग्निवरुणाभ्याम् इदं नमः ॐ सत्वं नो अग्ने वमो भवति निर्दिष्टो अस्या उषसौ व्यष्टौ अवयक्ष्मनो वरुणं दराणो वीहि मृडीकं सुहवो रयिधि स्वाहा इदमग्निवरुणाभ्याम् इदं नमः ॐ एवं मे वरुणश्रुति हवमद्या च मृडय त्वामवत्सुराचके स्वाहा इदं वरुणाय इदं नमः ॐ तन्त्रायामि ब्रह्मणा वन्दमानः सदा शास्त्रे यजमानो हविर्भिः हरेणमानो वरुणेन बोध्यरुषंसमान आयु प्रमोषि स्वाहा इदं वरुणाय इदं नमः ॐ ये ते शतं वरुणये सहस्रं यज्ञिया पाशा विदधामहन्तः तेभिर्नो अद्य सवितोत विष्णुर्विश्वे मुञ्चन्तु मरुतः स्वर्गः स्वाहा इदं वरुणाय सवित्रे विष्णवे विश्वेभ्यो देवेभ्यो मरुद्भ्यः स्वर्गेभ्यः इदं नमः ॐ अयाश्चाग्नेशनभिषस्ति पाश्च सत्यमित्वमया असि अयानो यज्ञं वहास्य यानो धेहि भेषजं स्वाहा इदमग्नये इदं नमः ॐ उदुत्तमं वरुणपाशमस्मदवाधमं विमध्यमं शताय अथा वयमादित्यव्रतैतमानागसो अदितैः स्याम स्वाहा इदं वरुणाय आदित्याय दितै च इदं नमः ॐ भवतन्ना समनसौ सचेतसा वरेपसौ मा यज्ञं हि श्रेष्ठं मा यज्ञपतिं जातवेदसौ शिवौ भवतमद्य नः